अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। श्री शंकर शिक्षायतनम यत् खलु वैदिकं शोध संस्थानं वर्तते देहल्याम्, अथ च दीनदयाल उपाध्याय गोरखपुर विश्वविद्यालय गोरखपुर इत्यस्य संस्कृत विभागः इत्यनयोः द्वयोः संयुक्त तत्वावधाने राजर्षि विद्या विमर्श इति नाम्नी राष्ट्रीय संगोष्ठी इदानीं प्रचलति इति समेषां न महान् प्रमोद विषयः। एतस्याः संगोष्ठ्याः इदानीं सादस्पत्यं निभालयन्ति। तत्र भवन्तः श्रीमन्तः अस्मत्प्रेष्ठाः अस्मत्प्रीतिभाजनानि श्री जवाहरलाल नेहरू केंद्रीय विश्वविद्यालयस्य संस्कृत एवं प्राच्य अध्ययन संस्थानस्य आचार्याः अथ च शंकर शिक्षायतनस्य समन्वयकाः अस्मत् अत्यन्तं प्रियाः विद्वांसः मीमांसकाः दार्शनिकाः कुशलवक्तारः संस्कृतं स्वकीये जीवने स्थापयन्तः आचार्याः डॉक्टर संतोष कुमार शुक्ल महाभागाः एतस्याः संगोष्ठ्याः मुख्यातिथित्वं निभालयन्ति। तत्र भवन्तः श्रीमन्तः गोरखपुरस्थ संस्कृत विभागस्य आचार्याः अध्यक्षाः नाना शास्त्र विचक्षणाः संप्रभुता संपन्नाः अध्यक्षाः डॉक्टर दीपक प्रकाश त्यागी महाभागाः अस्य सत्रस्य संचालकाः अस्माकं प्रियाः डॉक्टर मणिशंकर द्विवेदी महाभागाः आभासिक पटले युक्ताः सन्तः अस्यां संगोष्ठ्यां स्वकीयान् विचारान् प्रस्तोतुं ये समुगताः ते सर्वे अत्यन्तं विचक्षणाः संस्कृत विभागस्य विद्वांसः श्रेष्ठाः सुकवयः आलोचकाः समालोचकाः वेदज्ञाः नीतिज्ञाः धर्मशास्त्र पंडिताः दर्शन पंडिताः सर्वे विभागीयाः आचार्याः अन्ये च संयुक्ताः शोधच्छात्रादयः विशिष्टातिथयश्च। महानयं प्रमोदस्य अवसरः अस्माकं समेषामेव कृते यत् श्री शंकर शिक्षायतनेन विभिन्नान् ग्रन्थान् उरीकृत्य एतादृश्यः संगोष्ठ्यः वर्षपर्यन्तं प्रचलन्ति तमाम्। एतासु संगोष्ठीषु विविधाः विद्वांसः समागत्य स्वकीयान् विचारान् प्रस्तुवन्ति। तेषां विचारैः वयं शिक्षिताः स्मः। तेषां विचारैः कश्चन नूतनः पन्थाः अस्माकं समेषामेव दृष्टिपथं समायाति। अतः सर्वप्रथमम् अहम् एतस्याः समन्वयकवरान् शुक्ल महाभागान् अथ च मणिशंकरादीन् ये खलु तत्र युक्ताः सन्ति शिक्षायतने तान् सर्वान् स्वकीयाशीर्वचोभिः सभाजयामि, तेषाम् अभिनन्दनं च करोमि। इदानीं सर्वे एव भवन्तः जानन्ति यत् अस्माकं युगे केचन आधुनिकेऽपि युगे गत शताब्द्यामेव तादृशाः पुरुषाः भवन् ये खलु न केवलं वेदस्यापि तु सर्वस्य संस्कृत वाङ्मयस्य उपकारं चक्रुः। तेषु अन्यतमोऽस्ति विद्यावाचस्पति इति उपाधिभाजः आचार्याः मधुसूदन ओझा महाभागाः। तेषाम् अन्यतमाः शिष्याः सन्ति वेदवाचस्पतयः मोतीलाल शास्त्रीवर्याः। मोतीलाल शास्त्रीवर्यैः उपनिषद ज्ञानम् अथ च विविध ग्रंथगतं ज्ञानं स्वकीय सरल व्याख्या पद्धत्या स्वकीय वैज्ञानिक व्याख्या पद्धत्या च अस्माकं पुरतः सर्वे विषयाः सर्वाणि च तत्त्वानि प्रस्तुतानि। श्रीमद्भगवद्गीतायाः इदानीम् अस्य प्रसंगो वर्तते। श्रीमद्गीतामधिकृत्य तत्र तृतीयाध्याये राजर्षि विद्या विमर्शः तेषां मनस्सु जायते। तेषाम् एषा खलु काचन नूतना भावना वर्तते।
कश्चन नूतनः प्रकारः व्याख्यानस्य जानन्ते भवन्तः सर्वे यत् संस्कृत वाङ्मय ग्रन्थद्वयं तादृशं वर्तते यत्र नैकाष्टिकाः जाताः काव्य प्रकाशः अथ च श्रीमद्भगवद्गीता इति एतद्द्वयम् अधिकृत्य बह्व्यः टीकाः बहूनि च व्याख्यानानि जातानि किन्तु अद्यावधि पर्यन्तम् अत्र इदमेवोक्तम् अत्र इदमित्थम् इति वक्तुं वयं न शक्नुमः न कोऽपि शक्नुयात् वा। अतः तत्तद् विशिष्ट विपश्चितैः विद्वांसैः एतेषां ग्रन्थानां स्वमतिबुद्ध्यनुसारं व्याख्याः टीकाश्च क्रियन्ते। अस्माभिः तेषां समेषां व्याख्यानानाम् अध्ययनं च क्रियते। एतस्मिन्नेव क्रमे मोतीलाल शास्त्रीवर्याः समापतन्ति। प्रायः बह्व्यः उपनिषदः उरीकृत्य तैः विविधानि व्याख्यानानि दत्तानि सन्ति। इदानीं गीतामधिकृत्यापि तेषां तादृश एव विचारो वर्तते। यतोहि गीता ग्रन्थस्य पुष्पिकायां लिखितं वर्तते, सर्वे जानन्ति, श्रीमद्भगवद्गीतासूपनिषत्सु, अर्थात गीता खलु उपनिषदां सारः वर्तते। सर्वोपनिषदो गावो दोग्धा गोपाल नंदनः पार्थो वत्सः सुधीर भोक्ता दुग्धं गीतामृतं महत्। अतः श्रीमद्भगवद्गीतायां किं तावत् विवेच्यं वर्तते, कस्य तावत् विवेचनं तत्र वर्तते, अस्माकम् अस्मिन् कलिकाले कस्य प्रसंगः तत्र समायाति, दार्शनिक दृष्ट्या वा व्यावहारिक दृष्ट्या वा भौतिक दृष्ट्या वा तत्र किं तत्त्वं निहितं वर्तते, तत्र कानि कानि तत्त्वानि यथा यथं समुज्जृम्भन्ते इति सर्वान् खलु विषयान् आदाय अस्माकीनैः आचार्यैः तत्र तत्र विवेचनं क्रियत एव। वस्तुतः श्री मोतीलाल शास्त्री महाभाग मतानुसारेण गीताया भारतीय दर्शने भारतीय विचार सरणौ आत्मानम् अभिलक्ष्य नैकानि शास्त्राणि प्रवृत्तानि दृश्यन्ते। तत्र गीताशास्त्रमपि आत्मानमधिकृत्यैव परिवर्ति इति तेषां मतं वर्तते। गीताशास्त्रे तर्हि कीदृशः आत्मा व्याख्यातो वर्तते, सः कथयति तत्र गीतायां श्रीमद्भगवद्गीतायां शारीरिकः आत्मा व्याख्यायते। शारीरिकस्य आत्मनः तत्र गीतायां विवेचनं कृतं वर्तते। अतः अन्यानि कानि शास्त्राणि तत्र कस्यचन आत्मनः विवेचनं भवति, कस्यचन तत्त्वस्य आत्मतत्त्वस्य तत्र विवेचनं भवति, तर्हि ते वस्तुतः एतद् विषयकम् आत्मतत्त्व विचारकं शास्त्रं चतुर्धा विभजति। चत्वारः प्रकाराः तन्मतेन अत्र भवन्ति। केचते प्रकाराः सन्ति, केचते मतवादाः सन्ति। इत्युक्ते स्पष्टम् आयाति प्रथमम् उपनिषत् शास्त्रम् अपि आत्मतत्त्वस्य विवेचनं कुरुते, सम्यक् कुरुते। तत्र किं भवति, तत्र तु परात्पर शास्त्रं मन्यते, स्वीक्रियते विद्वद्भिः। उपनिषत् शास्त्रेषु उपनिषत्सु यत् खलु आत्मनः तत्त्वं विवेचितं वर्तते, सर्वं खलु तत्तत्त्वं परात्पर शास्त्रमिति बुद्ध्या अस्माभिः स्वीक्रियते, अस्माभिः विवेच्यते। एवमेव द्वितीयं शास्त्रं तत्र समायाति अस्माकं पुरतः, तत्तु गीताशास्त्रम् अस्ति। गीताशास्त्रे किं वर्तते, अव्ययशास्त्रम्। अव्ययस्य आत्मनः तत्र विवेचनं सम्यक् कृतमिति सर्वे वयं जानीमहे। अन्यत् किं शास्त्रं वर्तते आत्मविषयकं, तत्तु वेदान्तशास्त्रं विद्यते। वेदान्तशास्त्रे किम् अस्ति, तर्हि वेदान्तशास्त्रे अस्माभिः सगुण ब्रह्मशास्त्रं, तत्र अद्वैत वेदान्तः न समायाति। वेदान्त इत्युक्ते वेदान्तस्य अन्यानि प्रस्थानानि अस्माकं दशपदं समायान्ति। तत्र सगुण ब्रह्मण सगुणरूपेण आत्मनः यत् तत्त्वं परिवर्ति तत्र नेतं वर्तते, तस्य सम्यक् विवेचनं सम्यक् स्फुरणं जातम् इति वयं मन्यामहे। अन्यत् तुरीयं चतुर्थं यत् शास्त्रम् आत्मप्रतिपादकं वर्तते, तत् दर्शनशास्त्रं। साकल्येन सर्वाणि दर्शनानि संगृह्य एकं शास्त्रं यदि वक्तुम् उच्येत, तर्हि
तद्भवति दर्शन शास्त्रम। तत्र दर्शन शास्त्रे कस्य विवेचनं भवति? अक्षर ब्रह्मणः अक्षरात्मनः अक्षर पुरुषोत्तमस्य विवेचनं तत्र भवति। एतादृश प्रकारेण यदि वयं प्रयासं कुर्मः, यदि वयं प्रवेशं कुर्मः तत्र तत्र शास्त्रे, तर्हि ज्ञायते यत् गीता शास्त्रे आत्मा तत्व विवेचन परे गीता शास्त्रे अव्ययस्यात्मनः स्वरूपं निरूपि तत्र भगवता वासुदेवेनेति निश्चप्रचं ब्रूमहे वयम् इति। तत्र मोतीलाल शास्त्री वर्याणां किमवदानं वर्तते? मोतीलाल शास्त्री वर्यास्तु वस्तुतः यथा तेषां गुरवः आसन् मधुसूदन ओझा महाभागाः, ते वस्तुतः सकलस्यापि वेदस्य सकलापि वेद तत्वस्य वैदिक वाङ्मयस्य वैज्ञानिकीं व्याख्यां ते व्यदधुः। वैज्ञानिक रीत्या तत्र क्वचन अध्यात्मं तिष्ठति, क्वचन भौतिकत्वं तिष्ठति, क्वचन अन्यान्यपि मतानि तिष्ठन्तु नाम भवन्तु नाम, किन्तु मधुसूदन ओझा महाभागेन अस्माकं सर्वाणि शास्त्राणि वैज्ञानिक दृष्ट्या विविच्यन्त। तेषां विवेचनं वैज्ञानिक पथा वैज्ञानिक दृष्ट्यैव जातमिति सर्वे वयं जानीमहे। अतः तेषां शिष्येष्वन्यतमः मोतीलाल शास्त्री यो वर्तते सोपि तादृशीम् एव वैज्ञानिकीं व्याख्यां वितन्ते। अतः तत्र तत्र मुख्याधारः तु यः वर्तते एतेषां विचारे, तत्तु मुख्याधार स तु मुख्याधारः दर्शनमेव। बिना दर्शन पीठम वैज्ञानिक्याः पद्धतेः विचारः प्रसारः प्रख्यापनं भवितुं नार्हति इति जानीमहे। अतः तस्मिन् दार्शनिक पीठे स्थित्वा ते वैज्ञानिकीं व्याख्यां कुर्वन्ति इति तत्र कश्चन विशेषो वर्तते। अतएव स्वकीये व्याख्याने ते भगवत्पादं शंकराचार्यमपि उद्धरन्ति। तेषाम् उदाहरण पुरस्सरं तेषां निरसनं न कुर्वन्ति ते, किन्तु तेषाम् आदर्श रूपेण ते मार्गदर्शकाः आसन्, ते पथिप्रदर्शकाः आसन्। तेषां पन्थानम् अनुसृत्य तत्र यः विशेषो वर्तते, यद् वैज्ञानिकं तत्त्वं तत्र जरि जागर्ति, तत्र नरि नृत्यते, तत् तत्त्वं ते प्रकटीकुर्वन्ति, स्फुरीकुर्वन्ति, स्फुटीकुर्वन्ति, अस्माकं समेषां पुरतः स्थापयन्ति च। अतः यह राजर्षि विद्या विमर्श विषयः अस्माकं वर्तते, तत्रापि तेन तृतीयोऽध्यायः गृहीतः। तत्र प्रथम श्लोकादारभ्य 32 श्लोक पर्यन्तं विषयाः सप्तसु उपदेशेषु विभक्ताः दृश्यन्ते। तत्र तत्र क्वचन 3 श्लोकाः सन्ति, क्वचन 4 सन्ति, क्वचन 9 श्लोकाः सन्ति, क्वचन 7 श्लोकाः सन्ति इति तेषां तत्र तत्र यद् विवेचनं वर्तते ते मोतीलाल वर्याः वैज्ञानिक रीत्या तत्र निहितं रहस्यं स्फुटीकुर्वन्ति। तत्र प्रथमः यदि उपदेशः भवति, अर्जुनः पृच्छति, अयं तृतीयोऽध्यायः खलु कर्मयोगाध्यायः इति कथ्यते अस्माभिः। सांख्ययोगाध्यायो वर्तते द्वितीयोऽध्यायः, किन्तु अयम् अध्यायः कर्मयोगाध्याय इति संज्ञां धारयति। अतः अर्जुनः पृच्छति भगवन्तं वासुदेवं, ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन, तत्किं कर्मणि घोरे मां नियोजयसि केशव, व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि मे, तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् इति तत्र प्रश्नद्वयं वर्तते। तस्य मनसि विचिकित्सा कथं अजायत? भगवान् वासुदेवः द्वितीयाध्याये कर्मयोगम् अथ च बुद्धियोगम् उभयमपि योगं प्रस्तुतीकृतवान्, किन्तु तत्र तस्य अभिनिवेशः कुत्र वर्तते? तत्र पक्षद्वयं तेन स्फुटीकृतम् अस्ति, किन्तु कः पन्थाः आश्रयणीयः अर्जुनेनेति तस्य मनसि जिज्ञासा
जागर्ति स्म, किं कुर्याम हम, एषा जिज्ञासा कथम अजायत, अत्रापि काचन पृष्ठभूमि वर्तते। वस्तुतः सः युद्धकाम नासीत्, सः मोहग्रस्तो जातः। यदा कोऽपि मनुष्यः, कोऽपि जन्तुः, कोऽपि प्राणी मोहग्रस्तो भवति, तदा सः शास्त्राणि अतिरिच्य यत् तस्मै रोचते, यत् तस्मै तस्य मनसे रोचते, तत्रैव अभिनिवेशं कुरुते। इयं सामान्य मनोभावना वर्तते अत्र। अतः स्वकीयान् गुरून् दृष्ट्वा तस्य मनसि यः मोहः अजायत, तेन मोहेन तस्य वास्तविकी शास्त्रसम्मता या बुद्धिरासीत् सा बुद्धिः कुण्ठिता जाता। यदि मीमांसकानां मतमनुसरामः तर्हि तत्र स्मृति प्रमोषः जातः। केवलं विनोदार्थं कथयामि, तत्र स्मृति प्रमोष, तस्य स्मृतिः शास्त्रे या निरुद्धासीत् सा स्मृतिः क्वचन अपगता। अतः यः विषयः तस्य मनसि रोचते स्म, तमेव विषयं सः कर्तुकामः अभवत्। अतः एतादृश रूपेण तस्य मनसि इयं जिज्ञासा अजायत, यत् कर्म कुर्वाणि, अहं कर्म करोमि, आहोस्वित् अहं कर्म त्यागं करोमि। अत्रैव राजर्षि विद्यायाः प्रवेशो भवति। तेन भगवान् साक्षात् उपदिशति, उत्तरे साक्षात् भगवान् कथयति, लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया। तत्र लोकेस्मिन् भगवान् तं वारयति, तं संशोधयति। अहं निष्ठाद्वयं यत् प्रोक्तवान् अस्मि, वस्तुतः सा निष्ठा लौकिक मतम आश्रित वर्तते, लोकानामिदम अभिमतम आसीत्। आवाज नहीं जा रही है ना? गया, आ रही है सर, आ रही है सर, ठीक आ रही है। सा वस्तुतः तन्मतं भगवतः मतं नासीत्। भगवान् यन्मतं प्रस्तुतवान् तस्मै तन्मतं तस्य स्वकीयं मतं नासीत्, किन्तु लोके समाजे यन्मतं प्रतिष्ठितं वर्तते तस्यैव मतस्य तेन उद्घाटनं तत्र कृतमासीत्। अतः सः कथयति, लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता। लोकेस्मिन् न तु तस्य मते एषा निष्ठा वर्तते। अतः किन्तु वस्तुतः का स्थितिः वर्तते, भगवान् शंकरः कर्म त्यक्त्वा कर्म संन्यासस्य उपदेशं करोति, किन्तु वस्तुतः यदि वयं विश्वस्मिन् विश्वे मानव रूपेण स्मः, तर्हि अस्माभिः सर्वैरेव स्वकीय निर्दिष्टानि कर्माणि, कर्तव्यानि कर्माणि अनुष्ठेयान्येव इति भगवान् स्वयं वक्तुमीष्टे। तस्य मनसि इयमेव इच्छा। अतः सः बारंबारं कथयति, बारंबारं प्रस्तौति, यत् हि सः जनकस्य उदाहरणं ददाति। सः कथयति, कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः, कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोक संग्रहमेवापि संपश्यन् कर्तुमर्हसि पद्मपत्रमिवाम्बसा। तत्र केवलं यः विरोधोऽस्ति सः विरोधः आसक्तेः अस्ति। कर्मणा सह अनुषंगो न स्यात्, कर्मणा सह अस्माकं आसक्तिः न स्यात् इति भगवान् उपदिशति। किन्तु यदि अनासक्त भावेन अस्माभिः कर्म आचर्यते, अस्माभिः कर्म क्रियते, तदा कर्मजन्य फलाफलानि अपि नैव अवाप्तानि भविष्यन्ति। तस्य कर्मणः यत् फलम् अस्ति तत् फलम् अस्माकं नैव स्प्रष्टुं शक्नोति। अतः पद्मपत्रमिवाम्बसा, यदा पद्मपत्रं जले स्थितमपि जलस्पर्शात् भिन्नं वर्तते, जलस्पर्शात् दूरं वर्तते, तथैव मनुष्यस्य आत्मापि तैः कर्मभिः
न लिप्यते एतादृशैः कर्मैः कर्मभिः न लिप्यते इत्येव उपदेशं भगवान ददाति। अन्ते च स्वयमेव उद्घोषयति ये मे मतमिदं मन्ये 31तमः अयं श्लोकः तृतीयाध्यायस्य वर्तते। ये मे मतमिदं नित्य मनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये जनाः मम इदं मतं स्वीकृत्य मम इदं मतं मम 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 अस्मिन् मते मम मया प्रोक्तेऽस्मिन् मते स्वकीयां श्रद्धां दधानाः सन्ति एतस्य मम मतस्य पालनं स्वकीये जीवने कुर्वन्ति श्रद्धा सहिताः सन्तः कुर्वन्ति एतस्य असूयां न कुर्वते एतस्य निन्दां न कुर्वते एतादृशाः जनाः कर्म फलेन मुक्तिं प्राप्नुवन्ति प्राप्स्यन्ति च। अयमेव उपदेशः अत्र लोकेस्मिन् द्विविधा निष्ठा प्रथमे पूर्वे उक्तम् अन्ते च सः कथयति ये मे मतमिदम् इदं मतं भगवतः मतम् अतः भगवतः एव इदं मतं स्फुटीकर्तुं मोतीलाल शास्त्रिणः प्रवृत्ता अभवन्। अब भगवान पुनरपि वक्ति यत् ये त्वदेतभ्य सूयन्तो नानुतिष्ठन्ति मानवाः सर्वज्ञान विमूढास्तान् वृद्धि नष्टान चेतसः। ते अचेतसः सन्ति जे इदं मतं न आमनन्ति ते ये खलु असूयां कुर्वते निन्दां कुर्वते ये ते सर्वे सर्वज्ञान विमूढा सन्ति। अतः भगवतः मतं भगवतः यः खलु विचारः वर्तते सः विचारः एतादृक् प्रकारक एवास्ति यत् वयं स्वकीयं निर्धारितं कर्म कुर्मः स्वकीयां पद्धतिं स्वकीयां परिपाटीं स्वकीयां जन्मगतां स्वकीयां कुलगतां परिपाटीं पालयामः। यदि त्वं क्षत्रियोऽसि तर्हि तव कर्तव्यं युद्धस्य वर्तत एव तत्र मोहः नैव कार्यः। अतएव अन्ते भगवान वक्ति कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञान संभूतः प्रश्नं करोति नष्ट मोहः नष्टः तदा अर्जुनः उत्तरयति नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गत संदेहः करिष्ये वचनं तव इत्यरूपेण तस्य मनसि यः मोहः व्यापृत आसीत् तस्य मोहस्य नाश अभवत्। अतः मोहे नष्टे जाते सः स्वकीयं कर्तव्यं कर्म कर्तुम् उत्सहति उत्साहं करोति प्रवर्तते च। एवं प्रकार का एव विचाराः शास्त्रीयाः विचाराः तत्र भवता श्रीमता मोतीलाल शास्त्री वर्येण सर्वत्र स्वकीय व्याख्यानेषु न्यस्ताः उपदिष्टाः वर्तन्ते। मध्ये अस्माकं ये विचक्षणाः विद्वांसः संस्कृत विभागस्य सन्ति ते स्वकीयं स्वकीयं उपदेशात्मकं विषयं संगृह्य स्वकीयं उत्कृष्टं व्याख्यानं प्रस्तोष्यन्ति इति आशासन् अत्राधिक मनुच्य मात्र मिदमेवोक्त्या स्वकीयेन वचसा इदम् औद्घाटनिकं स्वकीयं व्याख्यानम् उपसंहरामि। तत्र भवद्भ्यः सर्वेभ्योऽपि शंकर शिक्षायतन संस्थेभ्यः अथ च संस्कृत विभागस्थेभ्यः सर्वेभ्यः स्वकीयान् धन्यवादान् वितरामि स्वकीयां वाचम् उपसंहरामि च इति शम्।